श्री श्रीगणेशाय नमः ॐ अस्य श्रीहनुमद्वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवडवानलहनु समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्थम् समस्तपापक्षयार्थम् सीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्रजपमहं करिष्ये कटपराक्रम सकलदिग्मण्डलयशोविता शोविता धवलीकृतजगत्रितय वज्रदेहरुद्रावतार लङ्कापुरी दहन उमा अमलमन्त्र उदधिबन्धन दशशिरः कृतान्तक श्वसन वायुपुत्र अञ्जनिगर्भसम्भूत श्रीरामलक्ष्मणानन्दकरकपिसैन्यप्राकार सुग्रीवसहयरणपर्वतोत्पाटन कुमारब्रह्मचारिन् गंभीरना सर्वपापग्रहवारण सर्वज्वरोच्चाटन डाकिनी ॐ ह्रीं ॐ नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्व्याहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर संतापज्वर तापज्वर, माहेश्वर माहेश्वरवैष्णवज्वरान् छिन्धि छिन्धि यक्षब्रह्मराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय ह्रां ह्रीं ॐ नमो भगवते महाहनुमते भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनीडाकिनीनां विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मा शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटन सर्वग्रहोच्चाटनपरबलक्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाशानन्तवासुकितक्षककर्कोटककालियान् यक्षकुलजलगत बिलगत रात्रिंचर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा राजभय चोरभय परमन्त्रपरयन्त्र परतन्त्रपरविद्याच्छेदय छेदय स्वमन्त्रस्वयन्त्र स्वतन्त्र स्वविद्याः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत् ृन्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा इति श्रीविभीषणकृतं हनुमद्वड्वानलस्तोत्रं सम्पू